हाँ। हरे नमः। कः श्लोकः इदानीम्? एकत्रिंशः। एकत्रिंशः। हाँ। हम्म। हाँ। हम्म। यौ रक्षिणी चक्षुः अभूत् पतङ्गः पक्ष्माणि विष्णोः अहनि उवे च तद्ब्रू विजृम्भः परमेष्ठि दिष्ण्यम् आपः अस्य तालु रस एव जिह्वा इत्युक्तम्। अत्र पतङ्गः नाम किम्? पतङ्गः नाम सूर्यः। ज्ञातं वा? पतङ्गः हम्म। सूर्यः। अहनि अन्निः अहनि इति भवति। हम्म। रात्रि अहनि देवानां मनुष्याणां च इत्युभे अपि विष्णोः पक्ष्माणि। विष्णोः पक्ष्माणि तानि अहनि। अहनि इत्यस्य अस्माकं मनुष्याणां दिवसकालः रात्रिकालः इति वर्तते। परन्तु अस्माकम् एकं वर्षं यद् वर्तते तद् देवतानां कृते एकं दिनं भवति। हम्म। एवञ्च इदानीं रात्रिकालः एवं दिवसकालः इत्युक्ते कस्य दिवसकालः कस्य रात्रिकालः इति चेत् उभयोः अपि देवतानां तथा मनुष्याणाम् उभयोरपि रात्रिकालः दिवसकालः इति उभे अपि विष्णोः पक्ष्माणि इति उक्तम्। परमेष्ठजिष्ण्यम् इति अपि वर्तते। अथवा परमेष्ठिजिष्ण्यम् आपः ब्रह्मपदं तालुः अधिष्ठानं रसः। रसः इत्यस्य मधुर आम्ल लवण कटु कषाय तिक्तभेदात् इति षड्रसाः इति उच्यन्ते। स एव रसः। अनन्तरं छन्दांसि अनन्तस्य गिरः गृह्णन्ति दंष्ट्रार्यमेतन् दंष्ट्रार्यमेन्दूडु गणाद्विजानि। इंदु उडुगणाः द्विजानि। अत्र कथं पदच्छेदः? अत्र बहुरूपत्वात् दंष्ट्रार्यमेन्दू इत्यादि अत्र उक्तम्। प्रतिमापेक्षया अङ्गानि भूरादीनि स्वरूपतः तदाश्रितानि तज्जानि ब्रह्मङ्गत्वं बहुत्वतः बह्वङ्गत्वं बहुत्वतः इति ब्रह्मतर्के एवम् उक्तम् इति उच्यते। अत्र कः विशेषः इति चेत् विराट् रूपी परमात्मा वर्तते। अत्र कश्चन काचित् जिज्ञासा वर्तते। जिज्ञासायाः उत्तरमपि अत्रैव उच्यते। इदानीं पूर्वं किमुक्तं? सूर्यः चक्षुरिन्द्रियः इत्युक्तम्। अन्तरिक्षलोकः चक्षुः इत्यपि उक्तम्। एवञ्च विराट् रूपस्य भगवतः परमात्मनः क्वचित् एवम् उच्यते, दंष्ट्रा इति उच्यते। पुनः अन्यत्र किमुच्यते? सूर्यः भगवतः चक्षुरिन्द्रियम् इत्युच्यते। एवञ्च एक एव सूर्यः सूर्यस्य वर्णनं द्विवारम् उक्तम् इति भाति। परन्तु देवतानां बहुरूपत्वं वर्तते। अतः एकेन रूपेण अयं सूर्यः
भगवतः परमात्मनः चक्षुष्सकाशात् चक्षुषः सः उत्पद्यते अनन्तरं रूपान्तरेण अयमेव सूर्यः पुनः दंष्ट्रात् उत्पन्नः एवञ्च क्वचित् दंष्ट्रात् सूर्यस्य उत्पत्तिः क्वचित् भगवतः चक्षुषः उत्पत्तिः इति एकस्यैव द्विवारम् उत्पत्तिः कथम् इति प्रश्नः न करणीयः सर्वत्रापि एवमेव ज्ञातव्यं भवति अतः पुरुषसूक्ते अन्यथा उच्यते अत्र किम् अन्यथा कुतः उच्यते इति चिन्ता मास्तु इत्येव अस्माभिः आकलनीयम् इति एकः अनन्तरम् इदानीं छन्दांसि अनन्तस्य गिरः गृह्णन्ति इति वर्तते छन्दांसि भगवतः अनन्तस्य गिरः गीः गिरौ गिरः अर्थात् वचनानि सर्वाण्यपि छन्दांसि भगवतः वचनानि एव इति उच्यते अनन्तरं सूर्यः चन्द्रः वर्तते दंष्ट्रार्यमेन्दूडगणाद्विजानि इति उक्तम् दंष्ट्रा वर्तते दंष्ट्रा अर्यमा इंदु उडुगणाः अत्र उक्तम् अतः अत्र योऽयं प्रश्नः अस्माभिः उद्घाटितः तस्य प्रश्नस्य उत्तरमपि अस्माभिः दत्तम् अर्यमेन्दु इति पदच्छेदः तत्र अर्यमा इन्दुः अनन्तरम् उडुगणाः अर्यमेन्दूडगणाः अर्यमा च इन्दुश्च उडुगणश्च अर्येन्दूडगणाः इति द्वन्द्वसमासः अर्यमा इत्यस्य अर्थः कः अर्यमा नाम सूर्यः इन्दुः नाम चन्द्रः अर्यमेन्दू अर्यमा च इन्दुश्च अर्यमेन्दू अर्यमेन्दू इति अत्र यदि पदच्छेदः एवं क्रियते अर्यमेन्दू इति वर्तते अर्यमेन्दू सूर्यचन्द्रौ इत्यर्थः अस्य दंष्ट्रा इति अत्र अन्वयः करणीयः अनन्तरम् उडुगणाः इत्यस्य नक्षत्राणि इत्यर्थः उडुगणाः नक्षत्राणि भगवतः द्विजानि द्विजानि इत्यस्य दन्ताः इत्यर्थः यतः द्विवारं जायते इति द्विवारं जायते इति अत्र अयं विशेषः द्विजः द्विजम् इति वर्तते द्विवारं जायते इति द्विजं किं दन्तः दन्तस्य द्विवारम् उत्पत्तिः अनन्तरं ब्राह्मणानां द्विजत्वम् आगच्छति अतः ब्राह्मणक्षत्रिय वैश्यानां कृते द्विज इति व्यवहारः वर्तते कुतः एते द्विजाः भवन्ति द्विवारं तेषाम् उत्पत्तिर्वर्तते एकवारं मातुः गर्भात् एकवारम् उत्पत्तिः अनन्तरं यदा उपनयन संस्कारः भवति तदानीं पुनः एकवारम् उत्पत्तिः इति ब्राह्मणक्षत्रियविषां द्विवारम् उत्पत्तिः वर्तते इति दृष्ट्या अत्र ब्राह्मणानां द्विजत्वम् उच्यते अतः द्विजः इति उच्यते द्विवारं जायते इति द्विजः एकनिमेषं हरि ओम् हरि ओम् हरि ओम् हेलो हरि ओम् हेलो हेलो ठीक है
ಓಕೆ ಆಯ್ತಾ ಎಲ್ಲಾನು ಕೂಡ ಹಾಗಾದ್ರೆ ಓಕೆ ವೆರಿ ಫೈನ್ ಇಲ್ಲ ಅಲ್ಲ ಲಗೇಜ್ ಎಲ್ಲ ಇದಕ್ಕೆ ಹೋಯ್ತಾ ಸರಿ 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 ವೆರಿ ಗುಡ್ ತಿನ್ಬಿಡು ಹಲೋ ಹಾ ಹಾ ಕೇಳುತ್ತೆ ಅಯ್ಯೋ ಕಥೆ ಅದೇ ಅಂದ್ರೆ ಅವರೆಲ್ಲ ಏನ್ ಗೊತ್ತಾ ಚಂದ್ರು ಅವ್ರದೆಲ್ಲ ಉಳಿತಾಯ ಇರ್ತದೆ ಅವರೆಲ್ಲ ಅದೇನೆ ನೋಡಿದ್ರು ಅಲ್ಲೇ ಮಲ್ಕೊಳ್ಳೋದು ಅಷ್ಟೇ ಬಸ್ಸಲ್ಲಿ ಓಕೆ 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 ಓಕೆಮ್ಮ ಓಕೆ ಓಕೆ ಬಾಯ್ ಮಾಡಿ उडुगणाः नक्षत्राणि द्विजत्वं ब्राह्मणक्षत्रिय विषामपि द्विजत्वम् उच्यते कुतः द्विवारं तेषाम् उत्पत्तिः एकवारं मातुः गर्भात् उत्पत्तिः पुनः उपनयनानन्तरम् अस्माकम् उत्पत्तिः भवति अतः अस्माभिः एवम् उच्यते मातुः गर्भात् कदा वा अस्माकम् उत्पत्तिर्भवति इति निश्चयेन रूपेण अस्माभिः वक्तुं न शक्यते अस्मिन् शुभे मुहूर्ते शुभे नक्षत्रे अस्यां राशौ इति वक्तुम् अस्माकं न शक्यते कदापि अस्माकम् उत्पत्तिः भवेत् अतः तत्र अस्माकं सामर्थ्यं किमपि नास्ति परन्तु यदा ब्राह्मणस्य उपनयनसंस्कारः भवति तदानीं पुनः स तु द्वितीय उत्पत्तिः या वर्तते सा उत्पत्तिः अस्मदधीना वर्तते अतः शुभे मुहूर्ते शुभनक्षत्राणां सञ्चारः यदा भवति राशीनाम् उच्चत्वं ग्रहाणाम् उच्चत्वं यदा भवति तदानीम् उपनयनसंस्कारं कर्तुं शक्यते तदानीं द्वितीयवारम् अस्माकम् उत्पत्तिर्भवति तेन किं जायते उपनयनात् पूर्वं यः पुरुषः अत्यन्तम् अलसः मन्दबुद्धिः आसीत् उपनयन अनन्तरं शीघ्रमेव तस्मिन् पुरुषे एव विशेषरूपेण सामर्थ्यम् आगच्छति बुद्धिमत्वम् आगच्छति सः चतुरो भवति तावत्पर्यन्तं यश्च रोगः येनं बाधते स्म सः रोगः नश्यति कुतः उपनयनकालः सुमुहूर्तकालः अस्मिन् काले पुनः द्विवारम् सः उत्पत्तिं गतवान् अतः अस्माभिः किं क्रियते अयं धार्मिकसंस्कारः इति मत्वा शुभे मुहूर्ते एव उपनयनसंस्कारः क्रियते तदानीं तस्य पुनः उत्पत्तिः इति उच्यते एवञ्च शुभनक्षत्रे शुभयोगे शुभकरणे शुभलग्ने यदा अयं पुरुषः उत्पन्नो भवति तदानीं तावत्पर्यन्तं योऽयं रोगः तं बाधते स्म स च रोगः अपगतो भवति अतः तावान् महिमा वर्तते अतः द्विजत्वम् एवं वक्तव्यम् इति तत्र उक्तम् अनन्तरं किमुच्यते छन्दांसि अनन्तस्य गिरः गृह्णन्ति दंष्ट्रा अर्यमा इन्दु दंष्ट्रा इति पदच्छेदः अर्यमेन्दू इति पदच्छेदः उडुगणाः इति पदच्छेदः ज्ञातं वा तत्र अर्यमेन्दूडुगणाः इति एकमेव पदम् इति न ज्ञातव्यम् अर्यमेन्दू अर्यमा च इन्दुश्च अर्यमेन्दू उडुगणाः द्विजानि अनन्तरं हासः जनोन्मादकरी च माया इति अत्र उक्तम् अत्र प्रगृह्यसंज्ञा अभावः
लिङ् व्यत्ययश्च लोकवैलक्षण्यज्ञापनाय इति ज्ञातव्यम्। अत्र द्विजानि इति कुतो वा प्रयोगः? यद्यपि द्विवारं जायते इति दन्तानामपि द्विजः इत्येव पुल्लिङ्गप्रयोगः लोके वर्तते किल। अत्र भागवते विशेषरूपेण द्विजानि इति उक्तं, नपुंसकलिङ्गप्रयोगः कृतः। अयं विशेषः। कः विशेषः? अस्माकं मुखे ये दन्ताः सन्ति तादृशलौकिकप्राकृतदन्ताः भगवतः न, किन्तु ज्ञानानन्दमयत्वं वर्तते तस्य दन्तानाम् अवयवानामपि इति द्योतयितुं तत्र द्विजाः इति पुल्लिङ्गम् अनुक्त्वा द्विजानि इति नपुंसकलिङ्गप्रयोगः कृतः। अत एव तथा उच्यते। एवञ्च द्विजानि दन्ताः। एवञ्च प्रगृह्यसंज्ञापि अत्र न आगच्छति। अत एव कुतः लोकवैलक्षण्यज्ञापनाय अत्र प्रकृतिभावः न वर्तते इति अत्र सूच्यते। अनन्तरं किमुक्तम् अत्र? छन्दांस्यनन्तस्य गिरो गृह्णन्ति दंष्ट्रा अर्यमेन्दु उड्गणाः द्विजानि हासः जनोन्मादकरी च माया इति उक्तम्। अनन्तरं माया इति वर्तते। माया इत्यस्य अर्थः कः? माया इत्यस्य मोहनशक्तिः इत्यर्थः। हासः, हासात् अभिव्यक्ता माया, मोहनशक्तिः या वर्तते सा शक्तिः भगवतः हासः। हासः नाम हासात्, हासात् अभिव्यक्ता का मोहनशक्तिः। इदानीम् एतत् सर्वं स्मर्तव्यम् अस्माभिः। यदा श्रीकृष्णः मन्दहासं करोति स्म तदानीं सर्वाः गोप्यः एकस्मिन् क्षणे एव मोहिताः आसन्। कुतः? इदानीम् अत्र उत्तरं वर्तते। यतः भगवतः हासः, हासाद् अभिव्यक्ता काचित् मोहनशक्तिः वर्तते। अत्र तदेव उक्तं, मोहनशक्तिः हासात् भगवतः हासाद् अभिव्यक्ता वर्तते। एवञ्च मोहनशक्त्या आवृताः गोप्यः क्षणादेव तद्वशाः बभूवुः इति ज्ञातव्यम्। अत्यन्तं समीचीनं वर्तते एतत्। अतः जनोन्मादकरी च माया दुरन्तसर्गः यदपाङ्गमोक्षः इति उच्यते। अनन्तरं दुरन्तसर्गः। दुरन्तसर्गः इत्यस्य अनवसानविश्वसृष्टिः। दुरन्तसर्गः इत्यस्य भगवतः सृष्टेः कश्चन कालः इति नास्ति। अर्थात् इदानीमेव सृष्टिकालः, प्रथमतः अयमेव सृष्टिकालः इति नास्ति। सृष्टिकालः आगच्छति, अनन्तरं प्रलयकालः आगच्छति, पुनः सृष्टिकालः आगच्छति, पुनः प्रलयकालः आगच्छति। एवं तेषाम् आगमनं सर्वदा भवत्येव। सरणिः वर्तते। अयमेव प्रथमः सृष्टिकालः इति कदापि न वक्तव्यम्। अतः किमुच्यते अत्र? दुरन्तसर्गः इति वर्तते। सर्गस्य सृष्टेः अन्तत्वं नास्ति। नाशः अयमेव अन्तिमः सृष्टिकालः इति वा आरम्भसृष्टिकालः इति वा नास्ति। अतः अनवसानविश्वसृष्टिः। विश्वसृष्टिं सर्वदा करोति भगवान्। अतः तस्य अनवसान सृष्टिः इत्यर्थः। दुरन्तसर्गः यदपाङ्गमोक्षः। अपाङ्ग यदा भगवतः अपाङ्गमोक्षः भवति तदानीं सृष्टिकालः भवति इत्येव उच्यते।
तदेव मध्वाचार्यैः उक्तं विश्वस्त्रितिप्रलयसर्गमहाविभूतिवृत्तिप्रकाशनियमावृत्तिबन्धमोक्षा यस्या अपाङ्गलवमात्रत ऊर्जिता श्रीः सा यत्कटाक्षबलवती अजितं नमामि इति उक्तम्। लक्ष्म्याः अपाङ्गकटाक्षादेव जगतः विश्वस्य सृष्टिस्थिति लय विसर्ग ज्ञानाज्ञानबन्धमोक्षाः सम्भवन्ति। सा लक्ष्मीः यस्य अपाङ्गलवमुदिता सा श्रीः यत्कटाक्षबलवती यत्कटाक्षेन लक्ष्म्याः एतादृश सामर्थ्यम् आगतम् इति चेत् भगवतः कृपाकटाक्षादेव इत्युच्यते। अतः तादृशम् अजितम् अहं नमामि इति उक्तम्। अतः आचार्य, भगवतः अपाङ्ग इति कथं शब्दः उत्पद्यते? अपाङ्गः तत्र कुतः दृष्टि अर्थः, दर्शनार्थः? अपाङ्ग, दर्शनार्थो नैव आम्। यदपाङ्गमोक्षः इति वर्तते तत् अपाङ्गः इत्येव उच्यते। अयं यद्यपि अपाङ्गमोक्षः इत्यस्य अर्थः कः? अपाङ्गमोक्षः इत्यस्य ये चक्षुः नयनं वर्तते किल, नयनस्य अन्तिमभागः वर्तते किल, सः अपाङ्गः इति उच्यते। एषः एवम् एषोऽपि स्यात्, तत्र अत्रापि स्यात्, अत्रापि स्यात् अथवा अत्रापि स्यात्, परन्तु अत्र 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 न अत्र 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 अपाङ्गमोक्षः अर्थात् अपाङ्ग, एषः भागः अपाङ्गः उच्यते। अपाङ्गः इति उच्यते। अस्तु। नयनयोः अन्तिम नयन नय नयनाख्यगोलं यद्वर्तते तस्य गोलस्य अन्तिमः भागः अपाङ्गः इति उच्यते। एवञ्च भगवान् पूर्णरूपेण चक्षुषः उन्मीलनं विधाय द्रष्टव्यम् इति नास्ति। केवलम् अस्मात् प्रदेशात् यदि कश्चन किरणः यदि आगच्छति तर्हि जगतः सृष्ट्यादिकं जायते इति उच्यते। अतः अपाङ्गमोक्षः इति उच्यते। अपाङ्गस्य मोक्षः। अनन्तरं किं वर्तते? हासः जनोन्मादकरी च माया दुरन्तसर्गो यदपाङ्गमोक्षः इति एतत् सर्वम् उक्तम्। अनन्तरं व्रीडोत्तरोष्टो अधर एव लोभो धर्मः स्तनो अधर्मपतश्च पृष्ठः कस्तस्य मेढ्रं वृषणौ च मित्रः कुक्षिः समुद्र गिरयो अस्ति संघाः इति उक्तम्। माया इत्यस्य मोहनशक्तिः इति पूर्वमपि उक्तम्। हास इत्यस्य मन्दस्मितम् इत्यर्थः। दुरन्तः अपारः दुरन्तसर्गः इत्यस्य दुरन्तः इत्यस्य अन्तः एव नास्ति, अपारः इत्यर्थः। अपारः सर्गः यस्य सः, दुरन्तः सर्गः यस्य सः दुरन्तसर्गः। अतः एव संस्कृतभाषायाम् अपाङ्ग इत्यस्य किम् उच्यते? कटाक्षवीक्षणम् इति उच्यते। कटाक्षः कटाक्षः अन्तिम अक्ष्णोः अन्तिमभागः कट इति उच्यते। यथा तट इति उच्यते किल, तद्वदेव कट इति उच्यते। एवञ्च कटाक्षः अपाङ्गः इति उच्यते। व्रीडा, व्रीडा नाम अत्र लज्जा इत्यर्थः। अनन्तरं व्रीडा
उत्तरोष्टः अदर एव अदरः इत्यस्य अदरोष्टः इत्यर्थः एव शब्दः अन्ययोगव्यवच्छेदः अधर्मपदः इत्यस्य अर्थः कः अधर्ममार्गः इत्यर्थः पृष्ठः नाम पृष्ठभागः इति अत्र अर्थः एवञ्च अत्र किम् उच्यते इदानीं व्रीडा वर्तते लज्जा वर्तते व्रीडोत्तरोष्टो अधर एव लोभः इति भगवतः व्रीडा इति या वर्तते सा व्रीडा भगवतः उत्तरोष्टः उत्तरोष्टो नाम एतदुत्तरोष्टः एतद् अधरः ओष्टः एवञ्च उत्तरोष्टः व्रीडा व्रीडा नाम लज्जा लज्जा का इति चेत् लज्जा नाम भगवतः उत्तरोष्टः लोभः वर्तते लोभो नाम कः लोभो नाम अधरोष्टः अधरोष्टः अनन्तरं धर्मः वर्तते एते गुणाः धर्मः कः भगवतः स्तनः इति उच्यते अधर्मः कः भगवतः पृष्ठप्रदेशः भगवतः जननेन्द्रियं नाम किम् इत्यस्य दक्षप्रजापतिः एव जननेन्द्रियम् अनन्तरं मित्रः इति वर्तते भगवतः वृषणं नाम किम् इत्यस्य मित्रः इति कश्चन देवः वर्तते स एव भगवतः वृषणम् इत्युच्यते अनन्तरं समुद्राः सन्ति किल समुद्राः एव भगवतः उदरम् अनन्तरं पर्वताः सन्ति किल लोके पर्वताः भगवतः अस्थीनि अनन्तरं नद्यः वर्तन्ते भगवतः नाड्यः प्रतिमायां देहे अस्माकं देहे नाड्यः कियन्तः कियत्यः वर्तन्ते नाड्यः 270,000 नाड्यः वर्तन्ते अतः नाड्यः भगवतः नाम नद्यः एव भगवतः नाड्यः अनन्तरं वृक्षाः वर्तन्ते भूमौ एवञ्च एते वृक्षाः भगवतः रोमाणि इति लोमाः इति उच्यन्ते नद्योस्य नाड्योत तनूरुहाणि महीरुहाः विश्वतनोः नृपेन्द्र हे नृपेन्द्र विश्वतनोः विश्वतनुः कः अंडकोशः एव भगवतः शरीरं भवति तादृश विश्वतनोः एतत् सर्वम् एवम् इति अत्र प्रतिपाद्यते एवञ्च अन्नं वर्तते अन्नं भगवतः वीर्यम् अनन्तरं वायुः भगवतः श्वासः आयुः भगवतः गमनक्रिया अनन्तरं गुणप्रवाहः भगवतः अन्याः क्रियाः गुणप्रवाहः अनन्तरं मेघाः वर्तन्ते मेघाः भगवतः शिरसि विद्यमानाः केशाः एव अत्र मेघाः भवन्ति अनन्तरम् उभे सन्ध्ये भगवतः वस्त्राणि मूलप्रकृतिः भगवतः हृदयम् अनन्तरं चन्द्रः भगवतः मनः चतुर्मुखः बुद्धिः रुद्रः अहङ्कारः अनन्तरं हयः भवति अन्यान्य ईशस्य केशान् विदुः अम्बुवाहान् वासस्तु सन्ध्ये कुरुवर्यभूम्नः अव्यक्तमाहुः हृदयं मनस्तु सह चन्द्रमाः सर्वविकारकोशः इत्येतत् सर्वमुक्तं गुणप्रवाहः
सत्त्वादिगुणप्रवाह कार्यरूपः प्राणिनां संसारः तस्य कर्म व्यापारविशेषः सन्ध्ये द्वे इति अत्र उक्तम्। अनन्तरं विज्ञानशक्तिं मतिमानमन्ति इति वर्तते। अत्र अव्यक्तम् इति उक्तम्। अव्यक्तं नाम किम् इत्यस्य अव्यक्तं नाम मूलप्रकृतिः इत्यर्थः। सर्वेषां कामादिविकाराणां कोशः इव आश्रयभूतः सः प्रसिद्धः मतिमामनन् तत्र मनस्तु स चन्द्रमाः सर्वविकारकोशः इति उक्तम्। अस्य अर्थः कः? सर्वविकारकोशः सः चन्द्रमाः भगवतः मनः इति अन्वयः। सर्वविकारकोशः इत्यस्य अर्थः कः? अर्थात् सर्वेषां जनानां कामादिविकाराणां कोशः आश्रयभूतः सः प्रसिद्धः चन्द्रमाः। यदा चन्द्रः पूर्णिमाचन्द्रः आगच्छति तदानीं जनानां मनसि कामोद्रेकः भवति। अतः कामादिविकाराणाम् आश्रयभूतः कः भवति? चन्द्रः भवति। तादृशचन्द्रः कः इति चेत् तदीयं मनः इति उक्तम्। भगवतः मनः एव चन्द्रमाः। चन्द्रस्य कामादिविकाराश्रयत्व आश्रय मनोभिमानित्वात् मनसः अभिमानी कः भवति? चन्द्रोऽपि भवति। ज्योतिषशास्त्रेऽपि मनःकारकः चन्द्रः इत्युच्यते। अतः आश्रयं मनः अभिमानित्वात् सर्वविकारकोशत्वोक्तिः युक्ता इति अस्माभिः ध्येयम्। यतः सर्वविकारकोशः इति कुतः उक्तम्? विकाराश्रयं मनः इति वक्तव्यमासीत्। सर्वविकाराश्रयः इति कुतः उक्तं नाम? परन्तु सर्वविकारकोशत्वोक्तिः प्रधानरूपेण कामाख्यस्य विकारस्य आश्रयस्थानं भवति अयं चन्द्रः। यदि कामाख्यगुणः भवति मनसि तर्हि सर्वं नश्यति। सर्वे कामादेव विद्यन्ते। कामः कस्मात् समुत्पद्यते? रजसः। काम एष क्रोध एषः रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येन मेह वैरिणम् इति कृष्णः भगवद्गीतायाम् उक्तवान्। अतः रजोगुणात् समुत्पन्नः अयं कामादिविकारः। सर्वेषां विकाराणां मूलरूपेण अयं कामविकारः वर्तते। तादृशकामविकारस्य आश्रयं भवति मनः। तस्य अभिमानित्वात् सर्वविकारकोशत्वोक्तिः अत्र युज्यते इति अस्माभिः ध्येयम्। विज्ञानशक्तिं विरिञ्चः नाम ब्रह्मा, मतिं बुद्धिम्। अनन्तरं गिरित्रः इत्यस्य अर्थः कः? गिरित्रः इत्यस्य गिरिः नाम कैलासपर्वतः। गिरिं त्राति इति गिरित्रः। कैलासस्य रक्षकः भवति कः? रुद्रः। अत्र तदेव उक्तम्। सर्वात्मनः अन्तःकरणं गिरित्रः इति उक्तम्। अनन्तरं गिरित्रः कैलासरक्षकः रुद्रः इति उक्तम्। सर्वात्मनः सर्वस्वामिनः अन्तःकरणम् अहङ्कारः। पुनः रुद्रः कीदृशः? कः रुद्रः इति चेत् सर्वात्मनः सर्वस्वामिनः अन्तःकरणम् अर्थात् अहङ्कारः। भगवतः अहङ्कारः एव अयं रुद्रः इति उच्यते इति उक्तम्। अश्वतरी उष्ट्रगजाः नखानि
अश्वाः अश्वतरी इति उच्यते। अश्वतरी नाम किम्? अश्ववद् भासते। अस्माकं किं लैन्स् भवति किल, देहस्य उपरि एवं एवं लैन्स् भवति किल, कर्णाटकभाषायां हेसरगत्ते इति किं तत् किम् उच्यते? पद्मावती ज्ञातं वा? आचार्य कुतः गिरित्रं पुंलिङ्गे? गिरित्रम् इति पुंलिङ्गे वा? किं? गिरित्रं पुंलिङ्गे वा नपुंसकलिङ्गे वा? कुतः नपुंसकलिङ्गे। शिवः नपुंसकलिङ्गे अस्ति? नैव, गिरित्रः अन्तःकरणं गिरित्रः। गिरित्रः, किन्तु अस्माकं पुस्तके गिरित्रम् इति लिखितम्। गिरित्रम् इति उच्यते वा? पुंलिङ्गे भवेत् वा? गिरित्रः इति वर्तते अत्र। गिरिं त्राति इति गिरित्रः, कैलासस्य रक्षकः गिरित्रः। गिरिं कैलासं त्रायते, त्रायते इति गिरित्रः। अथवा एवमपि वक्तुं शक्यते, गिरेः गीः गिरौ गिरः इति वर्तते। गिरिः इत्यस्य वायुः इत्यर्थः वर्तते। एवञ्च गिरेः इत्यस्य वायोः त्राणं यस्य सः इति वा गिरित्रः रुद्रः इत्यर्थः। तस्य मनीषा बुद्धिः ते वायवे मनवे बाधिताय इति श्रुतिः वर्तते। मनुः नामात्र स्वयंभुवो वा, मनीषा नाम विचारः, भगवद्विचारशक्तिजातत्वात् स्मृतिकर्तृत्वं मनसः वर्तते इति उच्यते। अनन्तरं निवासः इत्यस्य निवसनकर्म जनितत्वात् निवासः इति उच्यते। अव्यक्तमाहृदयं मनस्तु स चन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिं मतिमामनन्ति सर्वात्मनः अन्तःकरणं गिरित्रः। अश्वा अश्वतरि उष्ट्र गजाः नखानि। भगवतः नखानि कानि इति चेत् अश्वा अश्वतरि उष्ट्र गजाः भगवतः नखानि। सर्वे मृगाः पशवः श्रोणिदेशे इति उक्तम्। सर्वे मृगाः अनन्तरं पशवः श्रोणिदेशे। श्रोणिदेशे किं? श्रोणिदेशे स्थिताः इत्यर्थः। श्रोणिदेशे स्थिताः इत्यर्थः। तस्मात् अथवा तस्मात् जाताः, श्रोणिप्रदेशात् जाताः सर्व पशवः इति अस्माभिः ज्ञातव्यम्। हरये नमः। श्रीकृष्णार्पणमस्तु। धन्यवादः आचार्य, बहवः धन्यवादः।